ॐ श्री परमात्मने नमः। अथ षष्ठोऽध्यायः ध्यानयोगः। श्रीभगवानुवाच अनाश्रिता कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च धनिरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव। न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन। आरुरुक्षोर्मुनिर्योगं कर्मकारणमुच्यते योगरूढस्य तस्यैव क्षमाकारणमुच्यते। यदा हीनेन्द्रियातेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगरूढस्तदोच्यते। उत्तरेदात्मनात्मानं नात्मानम् अवसादयेत्। आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः।